ॐ नमो भगवते वासुदेवाय। दशमस्कन्धः। अथ पञ्चपञ्चाशत्तमोऽध्यायः। श्रीशुक उवाच। कामस्तु वासुदेवांशो दग्धः प्राग्रुद्रमन्युना देहोपपत्तये भूयस्तमेव प्रत्यपद्यत। स एव जातो वैदर्भ्यां कृष्णवीर्यसमुद्भवः प्रद्युम्न इति विख्यातः सर्वतो नवमः पितुः। तं संवरः कामरूपी हृत्वा तोकमनिर्दिशं स विदित्वात्मनः शत्रुं प्रास्योदन्वत्यगाद्गृहं तं निर्जगार बलवान् मीनः सोऽप्यपरैः सह वृतो जालेन महता गृहीतो मत्स्यजीविभिः। तं संवराय कैवर्ता उपाजहरुरुपायनं सूदामहानसं नीत्वा वद्यन् स्वधितिनाद्भुतं दृष्ट्वा तदुदरे बालं मायावत्यै न्यवेदयन् नारदो कथयत् सर्वं तस्याः शङ्कितचेतसः बालस्य तत्त्वमुत्पत्तिं मत्स्योदरनिवेशनम्। सा च कामस्य वै पत्नी रतिर्नाम यशस्विनी पत्युर्निदग्धदेहस्य देहोत्पत्तिं प्रतीक्षति निरूपिता संवरेण सासूपौदनसाधने कामदेवं शिशुं बुद्ध्वा चक्रे स्नेहं तदार्भके। नातिदीर्घेण कालेन सकार्ष्णीरूढयौवनः जनयामास नारीणां वीक्षन्तीनां च विभ्रमम्। सा तं पतिं पद्मदलायते क्षणं प्रलम्बबाहुं नरलोकसुन्दरम् सव्रीडहासोत्तभितभ्रुवीक्षति प्रीत्योपतस्थे रतिरङ्गसौरतैः। तामाह भगवान् कार्ष्णिर्मातस्ते मतिरन्यथा मातृभावमतिक्रम्य वर्तसे कामिनी यथा। रतिरुवाच भवान्नारायणसुतः संवरेणाहितो गृहात् अहं तेऽधिकृता पत्नी रतिः कामो भवान् प्रभो। एष त्वनिर्दशं सिन्धा वक्षिपच्छम्बरोऽसुरः मत्स्योग्रसीत्तदुदरा दिह प्राप्तो भवान् प्रभो। तमिमं जहि दुर्धर्षं दुर्जयं शत्रुमात्मनः मायाशतविदं त्वं च मायाभिर्मोहनादिभिः। परिशोचति ते माता कुररीव गतप्रजा पुत्रस्नेहाकुलादीनां विवत्सा गौरिवातुरा। प्रभास्यैवं ददौ विद्यां प्रद्युम्नाय महात्मने मायावती महामायां सर्वमायाविनाशिनीं। स च संवरमभ्येत्य संयुगाय समाह्वयत् अभिषह्यैस्तमाक्षेपैः क्षिपन् सञ्जनयन् कलिं सोऽधिक्षिप्तो दुर्वचोभिः पादाहत इवोरगः निश्चक्राम गदापाणि रमरसात्ताम्रलोचनः। गदामाविध्य तरसा प्रद्युम्नाय महात्मने प्रक्षिप्य व्यनदन्नादं वज्रनिष्पेषनिष्ठुरम्
तामापतन्तीं भगवान् प्रद्युम्नो गदया गदाम् अपास्य शत्रवे क्रुद्धः प्राहिणोत्स्वगदां नृप स च मायां समाश्रित्य दैतेयीं मयदर्शितां मुमुचेस्त्रमयं वर्षं कार्ष्णौ वैहायसोऽसुरः बाध्यमानोऽस्त्रवर्षेण रौक्मिणेयो महारथः सत्त्वात्मिकां महाविद्यां सर्वमायोपमर्दिनीम् ततो गौह्यकगान्धर्व पैशाचोरगराक्षसीः प्रायुङ्क्तशतशो दैत्यः कार्ष्णिर्व्यधमयत्सताः निशातमसिमुद्यम्य सकिरीटं सकुण्डलं सम्बरस्य शिरः कायात् ताम्रश्मश्रोजसाहरत् आकीर्यमाणो दिविजैः स्तुवद्भिः कुसुमोत्करैः भार्ययाम्बरचारिण्यां पुरं नीतो विहायसा अन्तःपुरवरं राजन् ललनाशतसङ्कुलं विवेशपत्न्या गगनात् विद्युतेव बलाहकः तं दृष्ट्वा जलदश्यामं पीतकौशेयवाससं प्रलम्बबाहुं ताम्राक्षं सुस्मितं रुचिराननं स्वलङ्कृतमुखाम्भोजं नीलवक्रालकालिभिः कृष्णं मत्वा स्त्रियो ह्रीता निलिल्युस्तत्र तत्रः अवधार्य शनैरीषत् वैलक्षण्येन योषितः उपजगमुः प्रमुदिताः शस्त्रीरत्नं सुविस्मिताः अथ तत्रासितापाङ्गी वैदर्भी वल्गुभाषिणी अस्मरत् स्वसुतं नष्टं स्नेहस्नुतपयोधरा कोऽन्वयं नरवैदूर्यः कस्य वा कमलेक्षणः धृतः कया वा जठरे केयं लब्धा त्वनेन वा मम चाप्यात्मजो नष्टो नीतो यः सूतिकागृहात् एतत्तुल्यवयो रूपो यदि जीवति कुत्रचित् कथं त्वनेन सम्प्राप्तं सारूप्यं सार्ङ्गधन्वनः आकृत्यावयवैर्गत्या स्वरहासावलोकनैः स एव वा भवेन्नूनं यो मे गर्भे धृतोर्भकः अमुष्मिन् प्रीतिरधिका वामः स्फुरति मे भुजः एवं मीमांसमानायां वैदर्भ्यां देवकीसुतः देवक्यानकदुन्दुभ्यामुत्तमश्लोक आगमत् विज्ञातार्थोऽपि भगवांस्तूष्णीमास जनार्दनः नारदो कथयत् सर्वं संवराहरणादिकम् तच्छ्रुत्वा महदाश्चर्यं कृष्णान्तः पुरयोषितः अभ्यनन्दन् बहूनब्दान् नष्टं मृतमिवागतं देवकी वसुदेवश्च कृष्णरामौ तथा स्त्रियः दम्पती तौ परिष्वज्य रुक्मिणी च ययुर्मुदम् नष्टं प्रद्युम्नमायात माकर्ण्यद्वारकौकसः अहो मृत इवायातो बालोदिष्ट्येति हा ब्रुवन् यं वै मुहुः पितृसरूपनिजेशभावास्तन्मातरो यदभजन् रहरूढभावाः चित्रं न तत् खलु रमास्पदबिम्बबिम्बे
कामेस्मरेक्षिविषये किमुतान्यनार्यः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे प्रद्युम्नोत्पत्तिनिरूपणं नाम पञ्चपञ्चाशत्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु।